चरकसंहिता सूत्रस्थानं 20ोऽध्यायः। महारोगाध्यायः। अथातो महारोगाध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। चत्वारो रोगा भवन्ति। आगन्तु वातपित्तश्लेष्मनिमित्ताः। तेषां चतुर्णामपि रोगाणां रोगत्वमेकविधं भवति ऋक्सामान्यात्। द्विविधा पुनः प्रकृतिरेषाम् आगन्तु निजविभागात्। द्विविधैचैषामधिष्ठानं मनः शरीरविशेषात्। विकाराः पुनरपरिसङ्ख्येयाः प्रकृति अधिष्ठानलिङ्गायतनविकल्पविशेषापरिसङ्ख्येयत्वात्। मुखानि तु खलु आगन्तोर्नखदशन पतनाभिचाराभिशापाभिषङ्गाभिघात व्यधबन्धन वेष्टन पीडन रज्जुदहन शस्त्राशनिभूतोपसर्गादीनि। निजस्य तु मुखं वातपित्तश्लेष्मणां वैषम्यम्। द्वयोस्तु खलु आगन्तु निजयोः प्रेरणमसात्म्येन्द्रियार्थसंयोगः प्रज्ञापराधः परिणामश्चेति। सर्वेऽपि तु खलु एतेभिप्रवृद्धाश्चत्वारो रोगाः परस्परमनुबध्नन्ति। न च अन्योन्येन सह सन्देहमापद्यन्ते। आगन्तुर्हि व्यथापूर्वं समुत्पन्नो जघन्यौ वातपित्तश्लेष्मणां वैषम्यमापादयति। निजे तु वातपित्तश्लेष्माणः पूर्वं वैषम्यमापद्यन्ते जघन्यौ व्यथामभिनिर्वर्तयन्ति। तेषां त्रयाणामपि दोषाणां शरीरे स्थानविभाग उपदेक्ष्यते। तद्यथा बस्तिः पुरीषाधानं कटिः सक्थिनी पादावस्थीनि पक्वाशयश्च वातस्थानानि। तत्रापि पक्वाशयो विशेषेण वातस्थानं। स्वेदो रसो लसिका रुधिरमामाशयश्च पित्तस्थानानि। तत्राप्यामाशयो विशेषेण पित्तस्थानम्। उरः शिरो ग्रीवा पर्वाण्यामाशयो मेदश्च श्लेष्मस्थानानि। तत्राप्युरो विशेषेण श्लेष्मस्थानम्। सर्वशरीरचरास्तु वातपित्तश्लेष्माणः सर्वस्मैच्छरीरे कुपिताः शुभाशुभानि कुर्वन्ति। प्रकृतिभूताः शुभान्युपचय बलवर्णप्रसादादीनि। अशुभानि पुनर्विकृतिमापन्ना विकारसंज्ञकानि। तत्र विकाराः सामान्यजा नानात्मजाश्च। तत्र सामान्यजाः पूर्वमष्टोदरीये व्याख्याताः। नानात्मजांस्त्विहाध्यायेऽनुव्याख्यास्यामः। तद्यथा 80वातविकाराः 40 पित्तविकाराः 20 श्लेष्मविकाराः। तत्रादौ वातविकारान् अनुव्याख्यास्यामः। तद्यथा नखभेदश्च विपादिका च पादशूलै च पादभ्रंशश्च पादसुप्तता च वातखुड्डता च गुल्फग्रहश्च पिण्डिकोद्वेष्टनै च गृध्रसी च जानुभेदश्च जानुविश्लेषश्च ऊरुस्तम्भश्च ऊरुसादश्च पाङ्गुल्यै च गुदभ्रंशश्च गुदार्तिश्च वृषणाक्षेपश्च शेफस्तम्भश्च वंक्षणानाहश्च श्रोणिभेदश्च विड्भेदश्च उदावर्तश्च खञ्जत्वै च कुब्जत्वै च वामनत्वै च त्रिकग्रहश्च पृष्ठग्रहश्च पार्श्वावमर्दश्च उदरावेष्टश्च हृन्मोहश्च हृद्रवश्च वक्ष उद्घर्षश्च वक्ष उपरोधश्च वक्षस्थोदश्च बाहुशोषश्च ग्रीवास्तम्भश्च मन्यास्तम्भश्च कण्ठोध्वंसश्च हनुभेदश्च ओष्ठभेदश्च अक्षिभेदश्च दन्तभेदश्च दन्तशैथिल्यै च मूकत्वै च वाक्सङ्गश्च कषायास्यता च मुखशोषश्च अरसज्ञता च घ्राणनाशश्च कर्णशूलै च अशब्दश्रवणै च उच्चैश्रुतिश्च बाधिर्यै च
वर्त्मस्तंभश्च वर्त्मसंकोचश्च तिमिरै च अक्षिशूलै च अक्षिव्युदासश्च भ्रूव्युदासश्च शङ्खभेदश्च ललाटभेदश्च शिरोरुक्च केशभूमिस्फुटनै च अर्दितै च एकाङ्गरोगश्च सर्वाङ्गरोगश्च पक्षवधश्च आक्षेपकश्च दण्डकश्च तमश्च भ्रमश्च वेपथुश्च जृम्भा च हिक्का च विषादश्च अतिप्रलापश्च रौक्ष्यै च पारुष्यै च श्यावारुणभासता च अस्वप्नश्च अनवस्थितचित्तत्वै च इत्यशीतिर्वातविकारा वातविकाराणामपरिसङ्ख्येयानाम् आविष्कृततमा व्याख्याताः। सर्वेष्वपि खलु एतेषु वातविकारेषु उक्तेषु अन्येषु च अनुक्तेषु वायोरिदमात्मरूपमपरिणामि कर्मणश्च स्वलक्षणं यदुपलभ्य तदवयवं वा विमुक्तसन्देहा वातविकारमेव अध्यवस्यन्ति कुशलाः। तद्यथा रौक्ष्यं शैत्यं लाघवं वैशद्यं गतिरमूर्तत्वमनवस्थितत्वं चेति वायोरात्मरूपाणि एवंविधत्वाच्च वायोः कर्मणः स्वलक्षणमिदमस्य भवति तं शरीरावयवमाविशतः तद्यथा स्रंस भ्रंस व्यास संग भेद साद हर्ष तर्ष कंप वर्त चाल तोद व्यथाचेष्टादीनि तथा खर परुष विशद सुशिरारुणवर्ण कषाय विरसमुखत्व शोषशूल सुप्तिसंकोचन स्तंभन खैजतादीनि च वायोः कर्माणि तैरन्वितौ वातविकारमेवाध्यवस्येत्। तं मधुराम्ललवणस्निग्धोष्णैरुपक्रमैरुपक्रमेत स्नेहस्वेदास्थापनानुवासननस्तः कर्म भोजनाभ्यङ्गोत्सादन परिषेकादिभिर्वातहरैर्मात्रां कालै च प्रमाणीकृत्य तत्रास्थापनानुवासनं तु खलु सर्वत्रोपक्रमेभ्यो वाते प्रधानतमं मन्यन्ते भिषजः तद्ध्यादित एव पक्वाशयमनुप्रविश्य केवलं वैकारिकं वातमूलै चिनत्ति तत्रावजितेऽपि वाते शरीरान्तर्गता वातविकाराः प्रशान्तिमापद्यन्ते यथा वनस्पतेर्मूले छिन्ने स्कन्धशाखाप्ररोह कुसुमफलपलाशादीनां नियतो विनाशस्तद्वत्। पित्तविकारांश्चत्वारिंशतमत ऊर्ध्वमनुव्याख्यास्यामः। ओषश्च प्लोषश्च दाहश्च दवथुश्च धूमकश्च अम्लकश्च विदाहश्च अन्तर्दाहश्च अंसदाहश्च ऊष्माधिक्यै च अतिस्वेदश्च अङ्गस्वेदश्च अङ्गगन्धश्च अङ्गावदरणै च शोणितक्लेदश्च मांसक्लेदश्च त्वग्दाहश्च मांसदाहश्च त्वगवदरणै च चर्मदलनै च रक्तकोठश्च रक्तविस्फोटश्च रक्तपित्तै च रक्तमण्डलानि च हरितत्वै च हारिद्रत्वै च नीलिका च कक्षा च कामला च तिक्तास्यता च लोहितगन्धास्यता च पूतिमुखता च तृष्णाधिक्यै च अतृप्तिश्च आस्यविपाकश्च गलपाकश्च अक्षिपाकश्च गुदपाकश्च मेढ्रपाकश्च जीवादानै च तमः प्रवेशश्च हरितहारिद्रनेत्रमूत्रवर्चस्त्वै च इति 40 पित्तविकाराः पित्तविकाराणाम् अपरिसङ्ख्येयानाम् आविष्कृततमा व्याख्याताः। सर्वेष्वपि खल्वेतेषु पित्तविकारेषु उक्तेषु अन्येषु चानुक्तेषु पित्तस्येदमात्मरूपमपरिणामि कर्मणश्च स्वलक्षणं यदुपलभ्य तदवयवं वा विमुक्तसन्देहाः पित्तविकारमेवाध्यवस्यन्ति कुशलाः। तद्यथा औष्ण्यं तैक्ष्ण्यं द्रवत्वमनतिस्नेहो वर्णश्च शुक्लारुणवर्जो गन्धश्च विस्रो रसौ च कटुकाम्लौ सरत्वै च पित्तस्यात्मरूपाणि एवंविधत्वाच्च
पित्तस्य कर्मणः स्वलक्षणमिदमस्य भवति तं शरीरावयवमाविशतः तद्यथा दाहौष्ण्यपाक स्वेदक्लेद कोथ कण्डू स्रावरागा यथास्मै च गन्धवर्णरसाभिनिर्वर्तनं पित्तस्य कर्माणि तैरन्वितं पित्तविकारमेवाध्यवस्येत् तं मधुरतिक्तकषायशीतैरुपक्रमैरुपक्रमेत स्नेहविरेकप्रदेहपरिषेकाभ्यङ्गादिभिः पित्तहरैर्मात्राङ्कालैः च प्रमाणीकृत्य विरेचनं तु सर्वोपक्रमेभ्यः पित्ते प्रधानतमं मन्यन्ते भिषजः तद्ध्यादित एवामाशयमनुप्रविश्य केवलं वैकारिकं पित्तमूलमपकर्षति तत्रावजिते पित्तेऽपि शरीरान्तर्गताः पित्तविकाराः प्रशान्तिमापद्यन्ते यथाग्नौ व्यपोढे केवलमग्निगृहं शीतीभवति तद्वत् श्लेष्मविकारांश्च 20 मत ऊर्ध्वं व्याख्यास्यामः तद्यथा तृप्तिश्च तन्द्रा च निद्राधिक्यै च स्थैमित्यै च गुरुगात्रता च आलस्यै च मुखमाधुर्यै च मुखस्रावश्च श्लेष्मोद्गिरणै च मलस्याधिक्यै च बलासकश्च अपक्तिश्च हृदयोपलेपश्च कण्ठोपलेपश्च धमनीप्रतिचयश्च गलगण्डश्च अतिस्थौल्यै च शीताग्निता च उदर्दश्च श्वेतावभासता च श्वेतमूत्रनेत्रवर्चस्त्वै च इति 20 श्लेष्मविकाराः श्लेष्मविकाराणाम् अपरिसङ्ख्येयानामाविष्कृततमा व्याख्याता भवन्ति सर्वेष्वपि खल्वेतेषु श्लेष्मविकारेषूक्तेष्वन्येषु चानुक्तेषु श्लेष्मण इदमात्मरूपमपरिणामि कर्मणश्च स्वलक्षणै यदुपलभ्य तदवयवं वा विमुक्तसन्देहाः श्लेष्मविकारमेवाध्यवस्यन्ति कुशलाः तद्यथा स्नेह शैत्य शौक्ल्य गौरव माधुर्य स्थैर्य पैच्छिल्य मार्त्स्यानि श्लेष्मण आत्मरूपाणि एवं विधत्वाच्च श्लेष्मणः कर्मणः स्वलक्षणमिदमस्य भवति तं शरीरावयवमाविशतः तद्यथा श्वैत्यशैत्यकण्डू स्थैर्यगौरव स्नेहसुप्ति क्लेदोपदेह बन्ध माधुर्य चिरकारित्वानि श्लेष्मणः कर्माणि तैरन्वितं श्लेष्मविकारमेवाध्यवस्येत् तं कटुतिक्तकषाय तीक्ष्णोष्ण रूक्षैरुपक्रमैरुपक्रमेत स्वेद वमन शिरोविरेचन व्यायामादिभिः श्लेष्महरैर्मात्राङ्कालैः च प्रमाणीकृत्य वमनन्तु सर्वोपक्रमेभ्यः श्लेष्मणि प्रधानतमं मन्यन्ते भिषजः तद्ध्यादित एव आमाशयमनुप्रविश्य उरोगतं केवलं वैकारिकं श्लेष्ममूलमूर्ध्वमुत्क्षिपति तत्रावजिते श्लेष्मण्यपि शरीरान्तर्गताः श्लेष्मविकाराः प्रशान्तिमापद्यन्ते यथा भिन्ने केदारसेतौ शालीयवषष्टिकादीनि अनभिष्यन्द्यमानानि अम्भसा प्रशोषमापद्यन्ते तद्वदिति भवन्ति चात्र रोगमादौ परीक्षेत ततोऽनन्तरमौषधं ततः कर्मभिषक् ज्ञानपूर्वं समाचरेत् यस्तु रोगमविज्ञाय कर्माण्यारभते भिषक् अप्यौषधविधानज्ञस्तस्य सिद्धिर्यदृच्छया यस्तु रोगविशेषज्ञः सर्वभैषज्यकोविदः देशकालप्रमाणज्ञस्तस्य सिद्धिरसंशयम् तत्र श्लोकाः संग्रह प्रकृतिर्देशो विकारमुखमीरणम् असन्देहोऽनुबन्धश्च रोगाणां सम्प्रकाशितः दोषस्थानानि रोगाणां गणा नानात्मजाश्च ये रूपं पृथक् च दोषाणां कर्म चापरिणामि यत्
पृथक्त्वेन च दोषाणां निर्दिष्टाः समुपक्रमाः सम्यङ् महति रोगाणाम् अध्याये तत्त्वदर्शिना इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने महारोगाध्यायो नाम 20ोऽध्यायः। समाप्तो रोगचतुष्कः।